अथ षट्त्रिंशत्तमं दशकम्। अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिथ स्वेनैव चान्ते वधम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्दितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदा त्वजेष्वपरजः पित्रोरधाः सम्मदम् लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापितवरं माता च ते दाद्वरान् पित्रा मातृमुदेस्तवा हृतवियद्धेदोर्नादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिम् लब्ध्वा तत्परशुन्तदुक्तदनुजच्छेदी महास्त्रादिकम् प्राप्तो मित्रमथाकृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आखेटोपगतार्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिः प्राणक्षेपसरोषगोहत च मूचक्रेण वत्सो हृतः शुक्रोज्जीवित तातवाक्यचलितक्रोधोऽथ सख्या समं बिभ्रद्ध्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सह वाहयन्त्रिकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशु शिक्षितिपतौ सम्प्रास्तुथाः सङ्गरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्रनिवहैर्व्याजृम्भिता योधनः सद्यस्त्वत्ककुठारबाणविदलन्निःशेषसैन्योत्करः भीतिप्रद्रुत नष्टशिष्टतनयस्त्वामापतद्धेहयः लीलावारितनर्मदा जलवलल्लङ्केशगर्वापहः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् चक्रे त्वय्यथ वैष्टवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं चितसर्वदोषमवधीः सोगात्परं ते पदम् भूयो मर्षितहेहयात्वजगणैस्तातेह ते रेणुकाम् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरथायुधस्त्वमकृथा विप्रद्रुहः क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन् निःक्षत्रियां मेदिनीम् तातोज्जीवनकृन्नृपालककुलं त्रिःसप्तकृत्वो जयन्
सन्तर्प्याथ समन्तपञ्चकमहारक्तक्रदौघे पितॄन् यज्ञे क्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुन्निहनिष्यतीति शमितो युद्धात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्रभूभृतितपस्तन्वन् पुनर्मज्जिता गोकर्णावधिसागरेण धरणीं दृष्ट्वार्थितस्तापसैः ध्यातेश्वासधृतानलस्त्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष माम् इति श्रीमन्नारायणीये परशुरामावतारं नाम षट्त्रिंशत्तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते।